जोहर्घ्यमर्पयामि भगवद्भवाय नमः मुखे शुद्ध आचमनीयं समर्पयामि वामदेवाय नमः स्नानम् अस्य श्रीरुद्रस्य प्रश्नस्य अनुष्टुप्छन्दः अघोरकृष्णमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषस्य रुद्रो देवता अग्निकर्जरमाजामिष्टगाजागंशरुद्रीये भवायकरुद्रवाराभिषेचनेन योगः नमः शम्भवे चाग्निहोत्रात्मनेऽङ्गुष्ठाभिजानमः मयोभवे च दर्शपो मंगलः एते मागो रुद्राभिदो दिक्षुश्रदा सहस्रजो वैशागो हेडैमहे असव्यो वदर्पदिनीलग्रीवो विलोहितः उदृषन्नदृषन्नुदहार्यः उदैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढिते अथोजे अस्पृशत्मानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तवमुभयोरात्मयोर्जियाम् यास्तदेहस्तैतमः पराताः गवोप अवदत्यधनुष्मकूतहस्राक्षविदे विशीर्यश्रियानां मुखा जवो नः सुमना भवा नमो ज्येष्ठाय जगनिष्ठाय नमः पूर्णजाय जापरजाय नमो मध्यमाय जापरुधाय आद्याय च नमः शेष्प्याय च फेन्याय च नमः सिगत्याय च प्रवाह्याय च नमः ईर्याय च प्रपथ्याय च नमः केमोलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोठ्याय च कृत्याय च नमः स्वल्प्याय च गेक्याय च काट्याय च गह्वरेष्ठाय च नमो प्रलयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च नमः पन्याय च पन्नविषद्याय च नमो रुद्राय नमो अस्तु एते सहस्रमयुतं राजा मृत्यो प्रत्याय हन्तवे यज्ञस्य मायया सर्वानपयजामहे प्राणानां ग्रन्थिररुद्रो माविषान्दगः हेरान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि शिवो अन्ना विष्णु सजोषते भागद्धन्तु वाङ्गिरः जुम्मेर्वाजेभिरागतम् पादश्च मे प्रथमश्च मे प्रगतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे जीवतिश्च मे सुखश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च आधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे चक्षश्च मे बलं च ममोजश्च मे सहश्च आजुश्च मे जरा च आत्मा च मे तनूश्च मे शपथ मे परम च मे अङ्गानि च मे स्थानि च मे परोमोष च मे शरीराणि च मे जैष्ठिकं च महाधिपत्यं च मे मन्य
यश्च मे भामश्च मे मश्च मे भश्च मे देवाच मे महिमाच मे परिवाच मे प्रतिमाच मे वर्ष्माच मे त्राहुयाच मे वृद्धञ्च मे वृद्धिश्च मे शक्तिश्च मे श्रद्धा च मे जगच्च मे धनञ्च मर्धिश्च मे क्लुप्तञ्च मे सुमतिश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे शीलञ्च मे लयश्च मार्तञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवादुश्च मे दीर्घायुष्मञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शैलञ्च मे सूषा च मे सुदिनञ्च मे ऊर्च मे सूमृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुच मे सग्धिश्च मे सपीतिश्च मे कृषश्च मे वृष्टिश्च मे चैत्रञ्च मौद्भिर्यञ्च मे रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षितिश्च मे कूयवाश्च मे अन्नञ्च मे क्षश्च मे व्रीहयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे हल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नभश्च मे यामाराश्च मे नैवाराश्च मे अश्मा च मे मृत्तिका च मे गरगश्च मे पर्वताश्च मे शकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे सीसञ्च मे त्रिभुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च महापश्च मे वीरुधश्च मघोषधयश्च मे पृष्ठभक्षञ्च मे पृष्ठभक्षञ्च मे ग्राम्याश्च मे भसव आरण्याश्च यज्ञेरकल्पन्तामृतञ्च मे विच्छिश्च मे भूतञ्च मे भूतिश्च मे वसुच मे वसतिश्च मे कर्मच मे शक्तिश्च मे अर्थश्च मे एमश्च मे इदिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे श्विनौ च म इन्द्रश्च मे मरुदश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अंतर्यामश्च म इन्द्रवायवश्च मे गयनश्च मे वैश्वरे पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषाः देवा यज्ञमदन्दना असन्तो अस्यासीदाज्यम् ग्रीष्म युग्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिः कृताः देवा यज्ञम् दन्तानाः अपघ्नन् पुरुषम् पशुम् तयज्ञम् बर्हिः प्रोक्षन्तो पुरुषं जातमग्रतः तेन देवाय दन्ता साध्याविषयस्तये तस्माद्यज्ञात् सर्वहुतः सम्भृतं वृषराज्यं पशुगुस्तागश्चक्रे वायव्यानो आरण्याग्राम्यास्तये तस्माद्यज्ञात् सर्वहुतः अथ सामाजयज्ञिरे छन्दागोऽधिजज्ञिरे
पूर्वेताध्याः सन्ति देवाः अभ्यः सम्भूतः पृथिव्यैरथाश्च विश्वकर्मणः समवर्तताभिः तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वपादानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवन्नं तमसः परस्तादमृतय भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते योनिम् मरीचीनां वदमिच्छन्तु वेदतः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुजं ब्राह्मञ्जनये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजम् वायौ इति मानुषी समाज्ञाः अथ दैवीः तृप्तिरिति वृष्टौ बलमिति विद्युति यश इति पशुषु ज्योतिरिति नक्षत्रेषु प्रजातिरमृतमानन्द इत्युपस्थे सर्वमित्याकाशे तत्प्रतिष्ठेत्युपासीत प्रतिष्ठावान् भवति तन्मह इत्युपासीत महान् भवति तन्मन इत्युपासीत मानवान् भवति तन्नम इत्युपासीत नम्यन्ते स्मै कामाः तद्ब्रह्मेत्युपासीत ब्रह्मवान् भवति तद्ब्रह्मणः परिमल इत्युपासीत पर्येण म्रियन्ते द्विषन्तः सपत्नाः पर्ये प्रिया भ्रातृजाः स यश्चायं पुरुषे यश्चासावादित्ये स एकः स य एवं विदुः तस्माल्लोकात् प्रेत्या एतमन्नमयमात्मानमुपसङ्क्रम्य एकं प्राणमयमात्मानमुपसङ्क्रम्य एकं मनोमयमात्मानमुपसङ्क्रम्य एकं विज्ञानमयमात्मानमुपसङ्क्रम्य एतमानन्दमयमात्मानमुपसङ्क्रम्य इमान् लोकान् कामान्ने कामरूप्यनुसञ्चरन् एतत्सामगायं नास्ते अहमस्मि प्रथमजारुतास्य पूर्वं देवेभ्यो अमृतस्य नाभायि यो वा ददाति स यदेवमा अहमन्नमन्नमदन्तमास्मि अहं विश्वं भुवनमभ्यभवां सुवर्णज्योतिः इत्युपनिषदु सहनामवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ब्रह्मेति व्यजानातु आनन्दाद्येव खल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दं प्रयन्त्यभिसंविशन्तीति सैषा भार्गवी वारुणी विद्या परमे व्योमन् प्रतिष्ठिता य एवं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवत्यसेना महान् कीर्त्या देवासिनमनुषास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः आचार्याय प्रियं धनमाहृत्य प्रजातन्तुं मा व्यवच्छेत्सीः संज्ञान्न प्रमदितव्यं धर्मान्न प्रमदितव्यम्
प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भोज्येन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् देववितुकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवत्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि एके चास्मच्छ्रेयागुंसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् ह्रिया देयम् धिया देयम् संविदा देयम् अथ यदि ते कर्म विजिगित्सा वा वृत्तविजिगित्सा वा स्यात् एतत्र ब्राह्मणाः संहर्षिणः युक्ताः अरूक्षा धर्मकामास्युः यथा ते दत्तवत्तेरन् तथा दत्तवत्तेथाः अथाभ्याख्यातेषु एतत्र ब्राह्मणाः संहर्षिणः युक्ताः अलोक्षा धर्मकामास्युः यथा ते तेषु वत्तेरन् तथा तेषु वत्तेथाः एष आदेशः एष उपदेशः एषा वेदोपनिषदु एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् सहना भवतु सहनौ भुनक्तु सह वीर्यम् करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दम् ब्रह्मणो विद्वान् न बिभेति कुतश्च नेति एतगुं हवावनतपति किमहं साधुना करवम् किमहं पापमकरवमिति स य एवं विद्वानेते आत्मानग्रस्पृणुते उभेश्चेवैष एते आत्मानग्रस्पृणुते य एवं वेद इत्युपनिषदो तस्मैवं विदुषो यज्ञस्यात्मा यजमानश्चद्धावत्ति शरीरविश्वमुरोपे निर्लोमानि बर्हिर्वेदशिखाहुतजन्योपत्कामहाज्यं मन्युः पशुस्तपोऽन्यत्रमश्च मजिता दक्षिणापाद्भोता प्राण उद्गाता चक्षुरद्धर्यर्मनो ब्रह्माश्रोत्रभट्टेत्यावद्ध्रियते सा दीक्षायतश्चापि यत्पिबति तदस्य सोमपानं यत्र मते तदुपसतो यत्सञ्जर